गोसावित्र्यै नमः। हरिद्रा कुङ्कुमं चैव सिन्दूरं कज्जलं तथा सौभाग्यद्रव्यमेतानि गृहाण परमेश्वरी माले। हरिद्रा कुङ्कुमादिमङ्गलद्रव्याणि समर्पयामि। माल्यादीनि सुगन्धीनि मालत्यादीनि वै प्रभो मया हृतानि पूजार्थं पुष्पाणि प्रतिगृह्यतां पुष्पमालिकां समर्पयामि। नामपूजां करिष्ये। ॐ ब्राह्म्यै नमः, माहेश्वर्यै नमः, कौमार्यै नमः, वैष्णव्यै नमः, वाराह्यै नमः, इन्द्राण्यै नमः, चामुण्डायै नमः, महालक्ष्म्यै नमः, गोसावित्र्यै नमः। नामपूजां समर्पयामि। धूपम् ॐ वनस्पतिरसोत्पन्नो गन्धाढ्यः सुमनोहरः अग्रे सर्वदेवानां धूपोऽयं प्रतिगृह्यताम्। धूपमाघ्रापयामि, स्थापितदीपं वर्षयामि, नैवेद्यं प्रोक्ष्य परिषिच्य। गोसावित्र्यै नमः। पात्रस्थित यथा संभव नैवेद्यं निवेदयामि। सर्वतेजांसि आर्तिक्यं प्रतिगृह्यताम्। गोसावित्र्यै नमः। नीराजनं वर्षयामि। नीराजनानन्तरे आचमनीयमाचमनं समर्पयामि। परिमलपत्रपुष्पाक्षतान् समर्पयामि। रक्षान्धरयामि। ॐ अपराधसहस्राणि क्रियन्ते अहर्निशं मया दासोऽयमिति मां मत्वा क्षमस्व परमेश्वरी। नमो देव्यै महादेव्यै शिवायै सततं नमः।